यो सर्पः मित्राणि। नमस्ते मित्राणि, सर्वे कथं सन्ति? सम्यक् सन्ति इति चिन्तयामि। अद्य एवमेव सायङ्काले भ्रमन् आगतवान् आसम्। अत्र अस्माकं गौतमग्रजः अपि अस्ति, तत्र द्रष्टुं शक्नुवन्ति। नमस्ते। नमस्ते। एवम् अस्तु मित्राणि, अत्रैव एवमेव अटन् आसम्। यो सर्पः मित्राणि पश्यन्तु, अत्र सर्पः वर्तते। यब्बो, अहं तत्रैव अधः गच्छन् आसम्। तत्समये एव सर्पराजस्य अत्र उपस्थितिः। मित्राणि, इदानीमेव नाम लैव् आगतवान् आसं खलु, गच्छन् आसम् अधः। तत्समये अब्बो भयङ्करः वर्तते। तिष्ठन्तु, पश्यामः। कुत्र गतमित्यपि न ज्ञातम्। कुत्र गतमित्यपि न ज्ञातं मित्राणि। तथापि सम्यक् आसीत् अनुभवः। दृष्टवन्तः खलु, एवमेव कुत्रचित् एवं गच्छन्ति चेत् अधः सर्वत्रापि मा गच्छन्तु। किमर्थं नाम कृमिकीटाः किमपि भवन्ति। अतः यावच्छक्तिः किञ्चित् सुरक्षितस्थले एव स्थित्वा प्रकृते सौन्दर्यस्य तत्र अनुभवं कुर्वन्तु। सर्वत्र किं तद्दृष्ट्वा तस्य स्पर्शनं कृत्वा एव अनुभोक्तव्यमिति नास्ति। अस्तु तर्हि, सुरक्षिताः भवन्तु। पुनः मिलामः अग्रिम व्लाग् मध्ये। तावता राम राम।